ओम श्री सच्चिदानंदाय नमः। ओम श्री परमात्मने नमः। ओम श्री माधवानंद सद्गुरुभ्यो नमः। ओम श्री माधवानंदं सच्चिदानंद विग्रहं यशेक्षण प्रसादेन तीर्णोऽहं भवसागरम्। ओम श्री गुरुगीता स्तोत्रमाला मंत्रस्य ईश्वर ऋषि नानाविधानि छन्दांसि श्री गुरुदेवता मम चतुर्विध पुरुषार्थ सिद्ध्यर्थे श्री गुरुप्रीत्यर्थे जपे विनियोग ऋषयवसु येषु सर्वपुराणज्ञ सर्वमात्मविदाम्बर गुरुमाहात्म्यं विशेषेण श्रोतुकामाहि वयं सदा आचार्यवान् हि पुरुषो वेदेत्यादिषु तिर्जगो तस्मात् सर्वप्रयत्नेन गुरुमाहात्म्यं वद प्रभो। त्वन्मुखात् तु यथा श्रुत्वा तथा सम्यगुपास्महे इत्येवं वचनं तेषां श्रुत्वा श्रुतौ ब्रवीदिदं श्रुत्वाच साधु पृष्ठं भगवदभिश्च लोकानां हितकारकैः भवन्तस्य तथा धन्या पवित्रा कुलभूषणाः येषां चैव गुरुसाक्षात् दैवतं परमं शुभं तेषां गुरुकथा लोके वल्लभा भवतां सदा। ते धन्याश्च कृतार्थाश्च सकलं देहधारणम् उद्धृतं च कुलं तेषु ये गुरुं समुपासते यस्य देवे परा भक्ति यथा देवे तथा गुरो तस्यैते कथिता यथा प्रकाशन्ते महात्मना कैलासशिखरे रम्ये भक्तिसाधनहेतवे प्रणम्य पार्वती भक्त्या शङ्करं परिपृच्छति। पार्वती उवाच ओं नमो देवदेवेश परात्पर जगद्गुरो सदाशिव महादेव गुरुदीक्षां प्रदेहि मे केन मार्गेण भो स्वामिन् देहि ब्रह्ममयो भवेत् तत्कृपां कुरु मे देव नमामि चरणौ तव। श्रीमहादेव उवाच मम रूपासि देवि त्वं तद्भक्त्यर्थं वदाम्यहं लोको प्रकारकः प्रश्नौ न केनापि कृतः पुरा हंसाव्यां परिवृतपत्रकमलैर्दिव्यैः जगत्कारिणी विश्वोदीर्णमनेकदेहनिलयं स्वच्छन्दमात्मेच्छया तत्तद्योगतया स्वदेशगतनं भावेकदीपाङ्कुरं प्रत्यक्षाक्षरविग्रहं गुरुपदं ध्यायेद्विबाहुं गुरुं। भूशब्दस्त्वन्धकारोऽस्ति भूशब्दस्तन्निरोधकः अन्धकारविरोधित्वात् गुरुरित्यभिधीयते यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकं तारकं भवसिन्धोश्च श्रीगुरुं प्रणमाम्यहं लोको प्रकारकः प्रश्नौ न केनापि कृतः पुरा दुर्लभस्त्रीषु लोकेषु तच्छृणुष्व यथा तथा किञ्चित् गुरुं विना नान्यत् सत्यं सत्यं वरानने मन्त्रयन्त्रादिविद्यानां स्मृतिरुच्चाटनादिकं शैवशक्त्यागमादीनि सन्ति बहुमतानि च अपभ्रंशेत् समस्तानां जीवानां भ्रान्तचेतसां वेदशास्त्रपुराणानि कृत्यानि गुरुकाम्या स्वयं लोके गुरुसाक्षात् जायते चैव तत्त्ववित् अज्ञोदानं तपस्तीर्थं व्रतं धर्मपरं च यत् गुरुतत्त्वमविज्ञाय मूढास्तेऽन्यपराजना गुरुबुद्ध्यात्मनो नान्यत् सत्यं सत्यं वरानने मोक्षार्थं हि प्रयत्नेन कर्तव्यं च मनीषिभिः गुरुविद्यासु सर्वेषां देहिनां ज्ञानसम्भव उदय स्वप्रकाशेन
गुरुशब्देन कथ्यते। देहि ब्रह्म भवेत् तस्मात् तत्कृपार्थं वदाम्यहम्। सर्वपापविमुक्तात्मा श्रीगुरुपादसेवनात् सर्वतीर्थावगाहस्य प्राप्नोति सफलं नरः। गुरुपादोदकं पीत्वा शेषं शिरसि धारयेत्। शोषणं पापपङ्कस्य जीवनं ज्ञानतेजसाम्। गुरुपादोदकं सम्यक् संसारार्णवतारकम्। अज्ञानार्तिहरंश्चैव जन्म कर्म निवारणम्। ज्ञानविज्ञानसिद्ध्यर्थं गुरुपादोदकं पिबेत्। गुरुपादोदकं पानं गुरुरुशिष्टभोजनम्। गुरुमूर्ते सदा ध्यानं गुरुस्तोत्रं सदा जपेत्। काशीक्षेत्रं निवासोऽसौ जाह्नवीश्चरणोदकम्। गुरुर्विश्वेश्वरः साक्षात् तारकं ब्रह्मनिश्चितम्। शिरःपादाङ्कृतं कृत्वा व्यासावक्षयो वटः। तीर्थराजप्रयागोऽसौ गुरुमूर्ते नमोऽस्तु ते। गुरुमूर्तिं स्मरे नित्यं गुरुर्नाम सदा जपेत्। गुरुराज्ञां प्रकुर्वीत गुरोरन्यं न भावयेत्। गुरुभक्ते चितं ब्रह्म प्राप्यते तत्प्रसादतः। गुरुमूर्ते सदा ध्यानं यथा स्वेरिणीयोषिता। निजाश्रमं स्वजातिं च स्वकीर्तिं पुष्टिवर्धनीम्। एतत् सर्वं परित्यज्य गुरोरन्यं न भावयेत्। अनन्याश्चिन्तयन्त्यो ये सुलभं परमं पदं तस्मात् सर्वप्रयत्नेन गुरुराराधनं कुरु। गुरुभक्ते स्थिता विद्या गुरुभक्त्या च लभ्यते। त्रैलोक्ये शूर्णवक्तारो देवाद्यसुरपन्नगाः। गुकारस्त्वन्धकारोऽस्ति ऋकारस्तेज उच्यते। अज्ञानग्रासकं ब्रह्म गुरुरेव न संशयः। गुकारप्रथमो वर्णो मायादिगुणभाषकः। ऋकारो द्वितीयं ब्रह्म मायाभ्रान्तिविमोचकम्। एवं गुरुपदं श्रेष्ठं देवानामपि दुर्लभम्। आहुः गणैश्चैव गन्धर्वादैश्च पूज्यते। एवं तेषां स सर्वेषां नास्ति तत्त्वं गुरोः परम्। आसनं शयनं वस्त्रं वाहनं भूषणादिकं साधकेन पदातव्यं गुरोः सन्तोषकारणम्। गुरोराराधनं कार्यं जीवित्वं च निवेदयेत्। कर्मणा मनसा वाचा सद्भिराराधयेद् गुरुम्। दीर्घदण्डं नमस्कृत्य निर्लज्जो गुरुसन्निधौ शरीरमर्थसम्प्राप्तं सद्गुरुभ्यो निवेदयेत्। कृमिविटभस्मनिष्ठान्तं दुर्गन्धमलमूत्रकं श्लेष्मरक्तत्वचा मांसं तनुरित्थं वरानने। संसारवृक्षमारूढा पतन्ति नरकार्णवे। श्रीगुरुचरणद्वन्द्वं यस्यां दिशि विराजते तस्यै दिशै नमस्कुर्यात् भक्त्या प्रतिदिनं प्रिये। गुरुपादप्रसादेन चिदात्मा लभ्यते सदा। येनोद्धृतमिदं विश्वं तस्मै श्रीगुरुवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर। गुरुरेव परं ब्रह्म तस्मै श्रीगुरुवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुज वेदान्तपद्मसूर्याय तस्मै श्रीगुरुवे नमः। यस्य स्मरणमात्रेण कैवल्यं लभते स्वयं सदैव सर्वसम्पत्ति तस्मै श्रीगुरुवे नमः। चैतन्यं शाश्वतं शान्तं
व्योमातीतं निरञ्जनं बिन्दुनादकलातीतं तस्मै श्रीगुरुवे नमः। स्थावरं जङ्गमं चैव मचरं चरमेव च येन व्याप्तं जगत्सर्वं तस्मै श्रीगुरुवे नमः। ज्ञानशक्तिसमारूढं तत्त्वमालाविभूषितं मुक्तिमुक्तिप्रदातारं तस्मै श्रीगुरुवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदायिने ब्रह्मज्ञानप्रभावेन तस्मै श्रीगुरुवे नमः। शोषणं भवसिन्धोश्च दीपनं मोक्षसम्पदा गुरुपादोदकं सम्यक् तस्मै श्रीगुरुवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः गुरुज्ञानात् परं तत्त्वं तस्मै श्रीगुरुवे नमः। मन्नाथस्त्रीजगन्नाथो मद्गुरुस्त्रीजगद्गुरु ममात्मा सर्वभूतात्मा तस्मै श्रीगुरुवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोपदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरुकृपा गुरुरादिरनादिश्च गुरुपरमदैवतं गुरुमन्त्रसमो नास्ति तस्मै श्रीगुरुवे नमः। सप्तसागरपर्यन्तं तीर्थस्नानफलं सदा गुरुपादोदकस्यापि सहस्रांशेन दुर्लभं गुरुरेव जगत्सर्वं ब्रह्मविष्णुशिवात्मकं गुरोः परतरं नास्ति तस्मात् सम्पूजयेद् गुरुं। ज्ञानविज्ञानमुक्तिश्च लभ्यते गुरुभक्तितः गुरोः समं ततो नान्यात् साधयेद् गुरुमार्गिणं। तस्मात् परतरं नास्ति नेति नेतीति वै श्रुतिः। मनसा वचसा चैव सर्वदाराधयेद् गुरुं। गुरुकृपाप्रसादेन ब्रह्मविष्णुमहेश्वरा सामर्थ्यं तत्प्रसादेन केवलं गुरुसेवया देवकिन्नरगन्धर्वा पितृयक्षासचारणा मुनयोऽपि न जानन्ति गुरुशुश्रूषणे विधिं। मदाहङ्कारगर्वेण तपोविद्याबलाधिकाः संसारकुहरावर्ते घटियन्त्रं यथा पुनः। न मुक्ता देवगन्धर्वा पितरो यक्ष किन्नरा ऋषयः सर्वसिद्धाश्च गुरुसेवापराङ्मुखाः। ध्यानं शृणु महादेवी सर्वानन्दप्रदायकं सर्वसौख्यप्रदंश्चैव मुक्तिमुक्तिप्रदायकं। श्रीमत्परं ब्रह्म गुरुं नमामि श्रीमत्परं ब्रह्म गुरुं भजामि श्रीमत्परं ब्रह्म गुरुं वदामि श्रीमत्परं ब्रह्म गुरुं स्मरामि। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमुदितं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधयुक्तं योगीन्द्रमेड्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं नमामि। हृद्यं भुजे कार्णिकमाध्यसंस्थं सिंहासने संस्थितदिव्यमूर्तिं ध्यायेद् गुरुं चन्द्रकला प्रकाशं सच्चित्सुखाभीष्टफलप्रदानं। नित्यं शुद्धं निराभासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं गुरुं ब्रह्मा नमाम्यहं। न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं।
शिवशासनतः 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 इदमेव शिवम् इदमेव शिवम् इदमेव शिवम् इदमेव शिवम् मम शासनतो मम शासनतो मम शासनतो मम शासनतः एवं विधं गुरुं ध्यात्वा ब्रह्म प्रकाशते स्वयं तदा गुरुपदेशेन मुक्तो भवति पार्वती गुरुसन्दर्शिते मार्गे मनःशुद्धि कृते यदा अनित्यं खण्डयेत् सर्वं यत्किञ्चित् दृष्टिगोचरं ज्ञेयं सर्वमनित्यं च ज्ञानं च मन उच्यते ज्ञानं ज्ञेयं समं कुर्यान्नान्यर्थोऽस्ति द्वितीयकः एवं श्रुत्वा महादेवी गुरुनिन्दां करोति यः स याति नरकं घोरं यावश्चन्द्रदिवाकरो यावत् कल्पान्तको देहः तावद्देवी गुरुं स्मरेत् गुरुलोपो न कर्तव्यः स्वच्छन्दो यदि भावयेत् मुकारेण न वक्तव्यं प्राज्ञशिशै कदाचन गुरुरग्रे न वक्तव्यमसत्यं च कदाचन गुरुं कृत्य तुं कृत्य गुरुं निर्जित्य वादतः अरण्ये निर्जले देशे स भवेद् ब्रह्मराक्षसः मुनिभिः पन्नगैर्वापि सुरैर्वा शापितो यदि कालमृत्युभयाद्वापि गुरुरक्षति सर्वदा यशक्ता हि सुराद्याश्च यशक्ता मुनयस्तथा गुरुशापहता क्षीणा स्वयं यान्ति न संशयः मन्त्रराजमिदं देवी गुरुरित्यक्षरद्वयं श्रुतिवेदान्तवाक्यानां गुरुसाक्षात् परं पदं ऋकारं च गुणातीतं ऋकारं रूपवर्जितं गुणातीतमरूपं च यो दद्यात् स गुरुस्मृतः श्रुतिस्मृतिमविज्ञाय केवलं गुरुसेवकाः ते वै सन्न्यासिनः प्रोक्ता इतरे वेशधारिणः गुरुकृपाप्रसादेन परमात्मा हि लभ्यते अनेन गुरुमार्गेण यन्तर्ज्योतिप्रकाशते आब्रह्मस्तम्भपर्यन्तं परमात्मा स्वरूपिणं स्थावरं जङ्गमं चैव प्रणमामि जगन्मयं वन्देऽहं सच्चिदानन्दं वेदातीतं जगद्गुरुं नित्यं पूर्णं निराकारं निर्गुणं स्वात्मसंस्थितं परात् परतरं देयं नित्यमानन्दकारकं हृदयाकाशमध्यस्थं शुद्धस्फटिकसन्निभं स्फटिकप्रतिमारूपं दृश्यते दर्पणे यथा तथा हृदि चिदाकारं पश्यामि गुरुभक्तितः अङ्गुष्ठमात्रपुरुषं ध्यायते चिन्मयं हृदि तत्र स्फुरति देवोऽयं दृष्ट्वा तत्कथयाम्यहम् अगोचरं तथा गम्यं रूपनामादिवर्जितं निःशब्दं तु विजानीयात् स्वभावो ब्रह्म पार्वती यथा निजस्वभावेन कर्पूरकुङ्कुमादिषु शीतोष्णादिस्वभावेन तथा ब्रह्म सुशाश्वतं स्वयं ब्रह्ममयो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटब्रह्मवत्तत्र ध्यानं भवति तादृशम् गुरुध्यानं तथा कृत्वा स्वयं ब्रह्ममयो भवेत् पिण्डे पदे तथा रूपे मुक्तास्ते नात्र संशयः पार्वत्युवाच पिण्डं किन्तु महादेव पदं किं समुदारितं रूपं च रूपातीतं च एतदाख्यायि शङ्करः श्रीमहादेवाच पिण्डं कुण्डलिनी शक्ति पदं हंसमुदारितं रूपं बिन्दुरिति ज्ञेयं रूपातीतं निरञ्जनं
यस्यावलोकनादेव सर्वसङ्गविवर्जित एकाकी निःस्पृहः शान्त स्थातव्यं तत्प्रसादतः गुरुध्यानात् तथात्यन्त्यं स्वयं ब्रह्ममयो भवेत् परात् परतरं नान्यत् सर्वमेव निरालयं लब्धं वाथ न लब्धं वा स्वल्पं वा बहुलं तथा निष्कामेनैव भोक्तव्यं सदा सन्तुष्टमानसं सर्वज्ञपदमित्यत्र देहि पूर्णमयो भवेत् सदानन्दः सदा शान्तो रमते यत्र कुत्रचित् अत्रावशिष्टदेशोऽपि सदेश पुण्यभाजन मुक्तस्य लक्षणं देवी तवाग्रे कथितं मया उपदेशो मया देवी गुरुमार्गेण दर्शितः गुरुभक्तिस्तथा ध्यानं सकलं तव कीर्तितं यनेन यद्भवेत् कार्यं तद्वदामि महाशये लोकोपकारकं देवी लौकिकं तु न भावयेत् लौकिकं भावयन्तज्ञा ते हि यान्ति भवार्णवम् ज्ञानी स्वभावयेत् सर्वं कर्म निष्कर्म साम्यति इदं तु भक्तिभावेन पठते श्रूयते यदि लिखित्वा तत्पदातव्यं दानं दक्षिणया सह गुरुगीताभिधं देवी शुद्धतत्त्वं मयोदितं भवव्याधिविनाशार्थं त्वदमेव जपे सदा गुरुगीताक्षरैकैकं मन्त्रराजमिदं प्रिये अन्ये च विविधा मन्त्रा कलां नार्हन्ति षोडशीं सर्वपापहरंश्चैव सर्वदारिद्र्यनाशनं यक्षराक्षरभूतादि चोरव्याघ्रभयापहं यं यं चिन्तयते कार्यं तं तं प्राप्नोति निश्चितः कामितस्य कामधेनु कल्पितस्य फलप्रदं चिन्तामणिचिन्तितस्य सर्वमङ्गलकारकं मोक्षकामो जपे नित्यं मोक्षसिद्धिमवाप्नुयात् यद्यत्कामं जपेद्यो वै तत्तत् कामफलं लभेत् अनन्तफलमाप्नोति गुरुगीता जपेन तु को जपेत् शाक्तशैवश्च गणपत्यस्य वैष्णव सर्वेषां सिद्धिदं देवी सत्यं सत्यं न संशय संसारमलनाशार्थं परमानन्दसिद्धये गुरुगीतां वशी स्नानं तत्त्वज्ञ कुरुते सदा स एव गुरुवत् साक्षात् सदा सद्ब्रह्मवित्तमः तस्य स्थानानि सर्वाणि पवित्राणि न संशय सैषा सद्धा पवित्रोऽसौ स्वभावाद्यत्र तिष्ठति तत्र देवगणा सर्वे क्षेत्रपीठे वसन्ति आसनस्थशयानो वा गच्छन् तिष्ठन् वदन्नपि अश्वारूढो गजारूढः सुप्तो वा जागृतोऽपि वा सुसीमांस सदा ज्ञानी गुरुगीता जपेन तु तस्य दर्शनमात्रेण पुनर्जन्म न विद्यते समुद्रे च यथा तोयं क्षीरे क्षीरं जले जलं भिन्ने कुम्भे यथाकाशस्तथात्मा परमात्मनि तथैव ज्ञानी जीवात्मा परब्रह्मणि लीयते ऐकेन रमते मुक्तो यत्र कुत्र दिवानिशम् एवं विधो महामुक्तः सर्वदा वर्तते तु यः तस्य सर्वप्रयत्नेन भक्तिभावं करोति यः गुरुसन्तोषिते सर्वे मुक्तास्त्रेणात्र संशय भुक्तिमुक्त्योदयतेषां कराग्रे वर्तते सदा अनेन प्राणिनः सर्वे गुरुगीता जपेन तु सर्वसिद्धिमवाप्नोति भुक्तिं मुक्तिं न संशय सत्यं सत्यं पुनः सत्यं कर्मसंज्ञं मयोदितं गुरुगीता समं नास्ति नास्ति तत्त्वं गुरोः परं गुरुर्देवो गुरुर्धर्मो गुरुनिष्ठा परन्तप गुरोः परतरं नास्ति सत्यं सत्यं वरानने धन्या माता पिता धन्यो धन्यो वंशकुलं तथा धन्या च वसुधा देवी
गुरुभक्तस्तु दुर्लभ शरीरमिन्द्रियं प्राण अर्थस्वजनबान्धव माता पिता कुलं देवं गुरुरेव न संशय आकल्पं जन्मनां कोट्या यज्ञव्रततपक्रिया तत्सर्वं सफलं देवी गुरुसन्तोषमात्रतः विद्याधनमदेनैव मन्दभाग्याश्चे नरा गुरुसेवां न कुर्वन्ति सत्यं सत्यं वदाम्यहं ब्रह्मविष्णुमहेशादि देवर्षि पितृकिन्नरा सिद्धचारणयक्षाश्च येऽपि मुनयो जनाः गुरुसेवा परं तीर्थ मन्यतीर्थं निरर्थकं सर्वतीर्थानि देवेशि सद्गुरो शरणाम्बुजे सर्वतीर्थफलं देवी पादाङ्गुष्ठे च वर्तते अतः पूर्वं मया देवी न कस्यै प्रिये रहस्यं नैव वक्तव्यं तवाग्रे कथितं मया सुगोप्यं च प्रयत्नेन येन ब्रह्म प्रयाससि मनसापि न वक्तव्यं ब्रह्मसान्निध्यकारकम् असन्तं चित्विभ्रान्तं श्रद्धाभावं विलोक्य वै प्रवक्तव्यमिदं देवी अन्यथा नैव सिद्ध्यति यस्यास्ति मनसि श्रद्धा तस्मै देयं वरानने अभक्ते वञ्चके धूर्ते पाखण्डे नास्तिके चटे मनुष्यापि न वक्तव्या गुरुगीता कदाचन सच्चिदानन्दरूपाय व्यापीने परमात्मने नमः श्रीगुरुनाथाय अविद्याग्रन्थिभेदिने गुरो बहवः सन्ति शिष्यवित्तापहारका तमेकं दुर्लभं मन्ये शिष्यसन्तापहारकम् संसारसागरसमुतरणेकमन्त्रं ब्रह्मादिदेवमुनिपूजितसिद्धमन्त्रं दारिद्र्यदुःखभवशोकविनाशमन्त्रं वन्दे महाभयहरं गुरुराजमन्त्रम् इति श्रीस्कन्दपुराणे उत्तरखण्डे श्रीउमामहेश्वरसंवादे श्रीगुरुगीतास्तोत्रं सम्पूर्णं सच्चिदानन्दमाधवान् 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 ॐ नमो नमस्ते गुरुवे महात्मने विमुक्तसङ्गाय सदोत्तमाय नित्याद्वयानन्दरसस्वरूपिणे भूम्ने सदा पारदयाम्बुधाम्ने वाक्यपुष्पाञ्जलिस्तोयं मया भक्त्या समर्पितं ब्रह्मविद्यापदस्यास्तु सद्गुरु श्रीपदाब्जयो गुरुभ्यां पदभ्यां सजानुभ्या मुरुषा शिरसा दृशा मनसा वचसा चेति प्रणामोष्टाङ्गैरितः स्वदेशिकसेव शरीरचिन्तनं भवेदनन्ताश तदेव चिन्तनं स्वदेशिकसेव तु पूजनं तथा भवेदनन्तस्य शिवस्य पूजनं स्वदेशिकसेव तु नाम कीर्तनं शिवादिशब्दस्य च कीर्तनं भवेत् स्वदेशिकसेव तु वादनं तथा भवेदनन्तस्य शिवस्य वादनं तस्माद् विद्वान् सर्वमेतद्विहाय श्रद्धायुक्तः सद्गुरुं सत्यनिष्ठं विद्याकोशं वेदवेदान्तनिष्ठं गच्छेन्नित्यं सत्यधर्मादियुक्तः गुरुचरणस्मरणेन पूज्याच स्वधितमच परिमुच्यते जन्तु नहि मरणप्रभवप्रणाशहेतुं गुरुचरणस्मरणादृतेऽस्ति किञ्चित् यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर
अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष कृपानिधे संसारसागरं घोरं तरतुमिच्छन्ति ये नरः गुरुगीताप्रभं प्राप्य शोकं पारं प्रयान्ति ते यत पादपद्मरजसा भावो मनुष्या प्राप्ता परं पदमिहेव सुखेन पूता वेदान्तपद्मरविमीडमसङ्गमीडे श्रीमाधवं गुरुमहं परमेशरूपम् सच्चिदानन्दबोधाय श्रीसरितापहारिणे माधवानन्दनामने मेजस्त्रं श्रीगुरुवे नमः। ओम श्री सच्चिदानंद माधवानंद सद्गुरुदेवतार्पणमस्तु। ओम तत्सद्ब्रह्मार्पणमस्तु। ओम जय सद्गुरु स्वामी जी, जय सद्गुरु स्वामी जी। आरती उतारो उतारो प्रभु अंतरयामी। ओम जय देव जय गुरुदेव गीतेय विनाश पदार्यापुरमा प्रभु पदार्यापुरमा भक्तव भगवान भक्तव भगवान वसिया छोरमा। ओम जय देव जय गुरुदेव सोमे सत्य स्वरूप धीरता शोभे प्रभु सुंदरता शोभे निरखे नर ने नार निरखे नर ने नार मुनिना मन लोभे। ओम जय देव जय गुरुदेव मंगल मूर्ति महाराज त्रिगुणातीत कावो प्रभु त्रिगुणातीत कावो पिंड ब्रह्मांड निपार पिंड ब्रह्मांड निपार भक्त जनने भावो। ओम जय देव जय गुरुदेव दियनुपम सार गाय वेदनी वाणी प्रभु गाय वेदनी वाणी उपनिषदनो सार उपनिषदनो सार संतरया जाने। ओम जय देव जय गुरुदेव प्रगट करुणागार भक्तों ने ब्रह्म विद्या प्रभु भक्तों ने ब्रह्म विद्या कोटि जन्म ना कर्म कोटि जन्म ना कर्म तेना क्या कापे। ओम जय देव जय गुरुदेव कर सद्गुरु सोय जीव कोई क जाने प्रभु जीव कोई क जाने
અખંડ આનંદ અદ્વૈત અખંડ આનંદ દ્વૈત તે સુખ તે માણે. ઓમ જય દેવ જય ગુરુદેવ. ને સમજે જે કોયતે કૈવલ્ય પદ પામે. પ્રભુ તે કૈવલ્ય પદ પામે. કૃષ્ણજી ભજ સોય કૃષ્ણજી ભજ સોય ગર્ભ વેદના વામે. ઓમ જય દેવ જય ગુરુદેવ. સદગુરુ સ્વામીજી જય સદગુરુ સ્વામીજી. આરતી ઉતારો આરતી તારો પ્રભુ અંતરયામી. ઓમ જય દેવ